नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमव्ययं तमुमापतिं लोकगुरुं नमामि नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणोचिन्त्यरूपं नमामि विश्वोद्भवीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरी प्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमाधव। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्वतीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपाणि भुवि दत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। विघ्नेश्वरं सम्प्रति हव्यकव्यं तथा गतिं लोक सदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवम्। नमामि सोमेश्वरमस्तुतन्त्रमुमापतिं तं विजयं नमामि नमामि विघ्नेश्वर नन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीड्यमुमाधवं देववरं नमामि। नमाम्यजादिश पुरन्दरादिसुरासुरैरचितपादपद्मं नमामि देवी मुखवादनानामीक्षार्थमक्षिततायं य ऐच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। इति श्री ब्रह्म महापुराणे शम्भुस्तुति सम्पूर्णा।